हरि ओम स्वागतम। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रम् अकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिम् वन्दे शुकतातं तपोनिधिम्। वागर्थाविव सम्पृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ वन्दे पार्वती परमेश्वरौ। भवतु। तैत्तिरीय उपनिषत् इत्यत्र आनन्दवल्ली इति विभागे एतावता अनुवाकत्रयं समाप्तम्। अनुवाकत्रये उक्तः विषयः कः? प्रथम अनुवाके तत्र वयं गुरु शिष्ययोः प्रार्थना अस्माकं ब्रह्म विद्याज्ञानं भवतु ब्रह्मज्ञानं भवतु तदर्थं निर्विघ्नं वयं तत् ज्ञानं प्राप्तुं शक्नुमः तदा अनुगृह्णातु इति आचार्य शिष्ययोः निमित्तं शिष्यस्य प्रार्थना इति वयं दृष्टवन्तः। तदेव द्वितीये किञ्चित् अन्नमय आत्मा प्राणमय आत्मा इत्यादि स्पर्शनं जातम्। तृतीये ఈ అన్నమయ एव ప్రాణమయ ప్రాణమయ एतत् स्वरूप एव मनोमय पर्यन्तं वयं तृतीयं ज्ञातवन्तः। इत्युक्ते यत्र वायुः प्राणायामम् इति वयं वदामः सः प्राणः। वयं तत् बहिः यत् शरीरं सर्वं दृश्यते तद् अन्नमयम्। यत् प्राणः अस्ति इति यत् प्रचलति तत् प्राणमयम्। यत् शरीरद्वयं प्राणमय आत्मा अन्नमय आत्मा इति। प्राणमयस्य अन्तः मनोमयः अस्ति इति वयं तृतीयं पर्यन्तं वयं ज्ञातवन्तः। तर्हि चतुर्थः अनुवाकः किं वदति इति परिशीलयामः। यतो वाचो निवर्तन्ते अप्राप्य मनसा सह आनन्दं ब्रह्मणो विद्वान् न बिभेति कदाचनेति तस्यैष एव शारीर आत्मा यः पूर्वस्य तस्माद्वा एतस्मात् मनोमयात् अन्यो आंतर आत्मा विज्ञानमयः तेनैष पूर्णः स वा एष पुरुषविद एव। तस्य पुरुषविधताम् अन्वयम् पुरुषविधः तस्य श्रद्धैव शिरः ऋतं दक्षिणपक्षः सत्यम् उत्तरपक्षः योग आत्मा महः पुच्छं प्रतिष्ठा तदपि एष श्लोको भवति इति चतुर्थः अनुवाकः। अत्र यदि वयं परिशीलयामः तर्हि किं वदति तात्पर्यमिति पश्यामः। वयं पूर्वं मनोमय आत्मा पर्यन्तं ज्ञातवन्तः। मनः इत्युक्ते केवलं वाक् यदस्ति तेन वयं ब्रह्मपदं प्राप्तुं न शक्नुमः। तत्र मनसा सह वाक् भवेत्। यदि मनसा सह इत्युक्ते तत्र मिलित्वा हृदय पूरकम् इति वा हृदयेन इति वदामः वा तत् प्रायः अत्र किञ्चित् अस्माकं व्यवहारनिमित्तम् स्वीकर्तुं शक्नुमः इति चिन्तयामि। तदा यदि वयं प्रार्थयामः तर्हि ब्रह्मविद्यां प्राप्तुं शक्नुमः वा इत्युक्ते तेन किं भवति? किमपि साधयितुं वयं पश्यामः सोपानानि कानि इत्युक्ते 10 सोपानानि सन्ति। किं वदन्ति? प्रथमसोपानम् एतत् इति वदन्ति। प्रथमसोपानानन्तरं
द्वितीयं कर्तव्यं किल तत्र एकादशं तु न कर्तुं शक्नुमः तथा एकस्य एकस्य अन्नमय शरीरस्य अन्नमय आत्मा प्राणमय आत्मा मनोमय आत्मा पर्यन्तं ज्ञातवन्तः इदानीं किं वदन्ति मनोमय आत्मातः वयम् अग्रे इतोपि अन्तः बुद्धिः अपि यदि कार्यं कुर्यात् इत्युक्ते तत्र विज्ञानमय आत्मा इति वदन्ति तावत् पर्यन्तम् अस्माभिः गन्तव्यम् इति तत्र प्राणमय आत्मस्वरूपः अपि अस्ति ततः मनोमय आत्मा अपि अस्ति मनोमयः एव पुरुषः इति ज्ञातवन्तः तर्हि अग्रे मनोमयस्य अभ्यन्तरे इत्युक्ते अन्तः विज्ञानमय आत्मस्वरूपः अस्ति तस्य ज्ञानम् आवश्यकं विज्ञानमय आत्मा चेत् सम्पूर्णं मनोमयं सर्वमपि विज्ञानेनैव यदि पूर्णं भवति तदेव विज्ञानमय आत्मा यदि विज्ञानमय आत्मा पर्यन्तं गच्छति एतत् किमपि न दृश्यते मनोमय प्राणमय तत्र अन्नमय इति न दृश्यते खलु यदि उन्नतश्रेणीं प्राप्स्यामः तर्हि अग्रे किं किम् अस्ति इति कुत्र न दृश्यन्ते खलु तत् अतः पूर्णं भवति मनोमयं पूर्णं भवति मनोमयस्य पुरुष आकृति तत्त्वम् अनुसृत्य पुरुषस्वरूपः भवति तादृश पुरुष आकृतिः निश्चयात्मक आकृतिः यद् भवति तत्र वेदार्थ विषयक बुद्धिस्वरूपम् एकं भवति तदेव विज्ञानमय आत्मा तस्य शिरः प्राणिः तत्र प्राणः इत्यादि सर्वमपि आसक्तिः एव आसक्तिः इत्युक्ते श्रद्धा एव ब्रह्मज्ञाननिमित्तं यदि श्रद्धा भवति तदेव विज्ञानमय स्थितिः तदेव तस्य शिरः इति यथा शास्त्रकर्तव्यं शास्त्रविहितं करणीयम् इति कर्तव्यम् इव बुद्धिनिश्चितं ऋतम् इति पूर्वं वयं दृष्टवन्तः अनुभवपूर्वकं यत् शास्त्रे उक्तं तत् यदि पालयति तत् ऋतं सत्यम् एकमेव इव दृश्यते न शास्त्रे उक्तं तत् पालयति चेत् ऋतं सत्यम् इत्युक्ते सर्वदा यदि ब्रह्मणः विषये ज्ञानं यत् ददाति तत् सत्यम् अतः ऋतम् इति दक्षिणपार्श्वे कस्य विज्ञानमयस्य सत्यस्वरूपः तत्र वामपार्श्वः एतस्य मध्ये समाधानम् इति वयं पूर्वमपि दृष्टवन्तः तत् आत्मस्वरूपः एवं शिरः प्राणः इत्यादयः विज्ञानमयस्य महत्तत्त्वं तस्य पुच्छाकृतिः अपि पुच्छाकृतिः इत्युक्ते अधः तत्सर्वं भूमिः इत्यादिकं विज्ञानमय प्रकाशमय मन्त्रम् एतत् चतुर्थः अनुवाकः प्रकाशमयः मन्त्रः इति पुनः एकवारं पदविभागं कृत्वा अनुवाकं पश्यामः यत्किञ्चित् अवगतवन्तः किल अन्नमय प्राणमय मनोमय अनन्तरम् अद्य वयं ज्ञातवन्तः विज्ञानमय कोशः वा तत्र सर्वम् अस्माकम् अन्तः अस्ति एतत् ब्रह्मज्ञाननिमित्तम् एतत् विज्ञानमय पर्यन्तं गमनम् आवश्यकम् इति तर्हि यतः वाचः निवर्तन्ते अप्राप्य मनसा सह आनन्दं ब्रह्मणः यः मनोमय पुरुषः एतत् यदि जानाति इत्युक्ते तत्र अन्नमय प्राणमय तः मनोमयम् इति यत् जानाति तस्य भयं न भवति कस्य भयं न भवति मनोमय पुरुषस्य भीतिः न भवति कस्मिन् विषये
पुनः जन्म पुनर्जन्म इति यदि आगच्छति इति मृत्युः विषये वा पुनः जन्म इति वा तस्य भयं न भवति। यः एतत् मनोमय पुरुषपर्यन्तं ज्ञानमस्ति तस्य मनोमयात् अस्य आन्तरः आत्मा विज्ञानमयः तेन एषः पूर्णः। मनोमयः विज्ञानमयेन पूर्णः। सः वै एषः पुरुषविदः। यदि विज्ञानमयं जानाति सः विज्ञानमय पुरुषः भवति। स एव तस्य पुरुषविदताम् अनु अयं पुरुषविदः तस्य श्रद्धा एव शिरः ऋतं दक्षिण पक्षः सत्यम् उत्तरः पक्षः योगः आत्मा महः पुच्छं प्रतिष्ठा तत् अपि एषः श्लोकः इति। राइट उपनिषत् इत्युक्ते अतः तत्र अज्ञाननाशकः आत्मज्ञान बोधकः इति उपनिषत् इति शब्दस्य तत्र निर्वचनमिति वा व्युत्पत्तिः वा। ओके अज्ञाननाशकः आत्मज्ञानबोधकः इति। अतः अज्ञानं नाशयित्वा आत्मज्ञानम् इत्युक्ते प्रथमम् आत्मा इत्युक्ते कः इति यदि जानीमः तर्हि तद्विषये ज्ञानमेव उपनिषत् इति। अस्तु अच्छा अनेन तत्र तात्पर्यं सर्वे अवगतवन्तः इति चिन्तयामि। भवतु जयतु जयतु संस्कृतं जयतु जयतु भारत।